वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वयं जानीमहे समग्रेऽपि विश्वे संस्कृतस्य प्रसारं कुर्वती संस्कृतभारती, तत्रापि राजस्थान प्रान्तस्य संस्कृतभारती अद्य आरभ्य विशिष्टव्याख्यानं सञ्चालयति। तत्र संस्कृतशास्त्राणां सान्दर्भिकता इति विषयम् आधारीकृत्य किञ्चित् वक्तुम् ईहे। सर्वप्रथमं सान्दर्भिकता का भवति, तस्य कोऽर्थः इति अस्माभिः ज्ञेयः। सम्पूर्वकोऽयं दृभधातुः सन्दर्भे अर्थे किंच दृभि ग्रन्थे इत्यर्थे वर्तते। अतः संदर्भ शब्दः द्योतयति मूलं किंच मूलेन मिश्रितं शास्त्रान्तरादिकं व्यवहारान्तरादिकं वाग्व्यापारं वा। तत्र सान्दर्भिकाः येऽपि विषयाः ते प्रासंगिकाः अपि स्युः, तदर्थं सान्दर्भिकतायाः चर्चा क्रियते। वयं जानीमहे पुरुषार्थ चतुष्टय साधिकासु बहुविधासु विद्यासु संस्कृत वाङ्मय प्रतिपादिता विद्या उत्तमोत्तमा। यतो हि विश्वस्य पुरुषैः अर्थ्यन्ते धर्मः अर्थः कामश्च, तथापि धर्मार्जितैः अर्थैः जीवने काम्यानि सम्प्राप्यापि मनुष्याः सर्वेभ्यो मुक्तिं कामयन्त एव। परम शान्तिरूपा आत्मनः विश्वस्य च कृते। अतएव उक्तं सा विद्या या विमुक्तये। तत्र भवति प्रश्नः, किं विमुक्तिरेव अस्माकं संस्कृतशास्त्राणां संस्कृतविद्यायाः वा लक्ष्यम् उताहो अन्यदपि? वक्तुम् उचितं यत् नहि केवलं विमुक्तिरेव लक्ष्यभूता वर्तते। मानवजीवने धर्मोऽपि आवश्यकः, अर्थोऽपि जीवननिर्वाहाय उपादेयः। अर्थैश्च ऐहलौकिककामानां पूर्त्या सह विमुक्तिः काम्या। अतः अस्माकं मीमांसावचनं वदति, यतोऽभ्युदयनिःश्रेयसाधिगमः सः धर्मः। अथवा धारणात् धर्मेत्याहुः धर्मो धारयते प्रजाः। किंच धृतिः क्षमा दमोस्तेयं शौचमिन्द्रियनिग्रहः धीर्विद्या सत्यमक्रोधो दशकं धर्मलक्षणं। तथा च श्रुतिः स्मृतिः सदाचारः स्वस्य च प्रियमात्मनः एतत् चतुर्विधं प्राहुः साक्षात् धर्मस्य लक्षणम्। अत्र सान्दर्भिकता अधुना महामारी कोरोना नामक महामारी रोग काले स्पष्टं दृश्यते। योऽयम् अस्माकं धर्मशास्त्रिभिः सदाचाराः प्रतिपादिताः, किंच प्रतिपादितानां सदाचाराणां पालनम् अस्माकं जीवने जनैः क्रियते स्म। तत्र मन्ये स्वातन्त्र्यकालात् परं कदाचित् ह्रासः सञ्जातः, किन्तु अद्य पुनः समग्रेऽपि विश्वे अयं सदाचारः यः स्मदीयः सः पाल्यते। यथा अस्माकं परम्परा सदाचारस्य
करौ संयोज्य वयं नमस्कारं कुर्मः न च हस्तं सम्मेल्य सापाल्यते। किंच स्पर्शादि विषयेपि अस्माकं काचित् व्यवस्था। अधुना स्पर्शादेव अयं रोगः जायमानः, अन्ये च रोगाः जायन्ते। अस्माकं शास्त्रकाराः शास्त्रविदः पूर्वतः एव जानन्ति स्म यत् अनेकेऽपि विषाणवः भवन्ति ये च संस्पर्शादेव शरीरे आगच्छन्ति, जनान् पीडयन्ति। तद्विषये अस्माकं शास्त्राणाम् अधुना उपयोगिता वर्तते। वस्तुतः सदाचारमात्रमेव नहीं, प्राणिमात्रस्य च अभ्युदय साधको यः धर्मः तत्र वेदाः स्मृतयः वेदांगानि आयुर्वेदशास्त्रं दर्शनानि ज्योतिषं वास्तुशास्त्रं कामशास्त्रं अर्थशास्त्रं नीतिशास्त्रं पुराणानि इतिहासः नानाविध शिल्प विज्ञानादि शास्त्राणि च स्वाध्यायपरायणैः तपोनिष्ठैः अस्माकं ऋषि मुनिभिः आचार्यैश्च संस्कृत वाङ्मय रूपाणि विरचितानि। सदाचारः वस्तुतः सदाचार पालन पूर्वकम् एतानि अधीत्य अर्थोपार्जन समर्थाः जनाः जायन्ते स्म। अर्थोपार्जने सदाचारः न्यायाचारश्च आवश्यको मतः। अतएव मनुः सदाचार विषये संसारं प्रावोचयन्नवोचत्। एतद्देश प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। अयि भोः भवन्तः पश्यन्तु, युगमिदम् अर्थयुगं वर्तते। तत्र अर्थप्राप्तये बहुविधाः अनर्थाः अत्र आचर्यन्ते स्म जनैः इति अनर्थाः आचर्यन्ते अपि इत्यपि वयं पश्यामः। किन्तु अस्माकं ऋषिः वेदव्यासः पूर्वकाले एव अनुभूतवान्। सः अस्मभ्यम् उपदेशं प्रायच्छत्। सः स्वयं वदति, ऊर्ध्वबाहुविरौम्येष न कश्चित् शृणोति मे, धर्मादर्थश्च कामश्च किं त्वया न सेव्यते। इयं सान्दर्भिकता अस्माकं शास्त्राणां वर्तते, यच्च शास्त्रं सदाचारं सर्वत्र शिक्षयति। कान्या कथा। अस्मिन् महामारी काले, महारोग संक्रमण काले वयं चिकित्सकान् पश्यामः। चिकित्सा सेवायां रतान् च तान् विशेषज्ञान् पश्यामः। इतः पूर्वमपि वयं दृष्टवन्तः यत् ते च चिकित्सकाः वस्तुतः चिकित्सां कुर्वन्तोपि धनं प्रति आकृष्टाः आसन्। किन्तु अस्माकं शास्त्रं किञ्चित् भिन्नमेव निर्दिशति। चिकित्सकानां पितामहः धन्वन्तरिः पूर्वमेव अवोचत्, न त्वहं कामये राज्यं न भोगान् न सुखानि च, कामये दुःखतप्तानां प्राणिनामार्तिनाशनम्। अस्मिन् काले समग्रेपि देशे एव नहि समग्रेपि विश्वे ते चिकित्सा क्षेत्रे निष्णाताः चिकित्सकाः सेवाकर्मिणः अन्ये च प्राणिनाम् उपकाराय प्राणिनां जीवन रक्षणाय यादृशं कर्म कुर्वन्ति प्रशंसार्हं। तत्र अवश्यम् अस्माकं शास्त्राणां यद् वचनं वर्तते तद् वचनम् अधुनापि सन्दर्भं प्रतिपादयति, अस्माकं शास्त्राणां च सान्दर्भिकताम् उद्घोषयति। नहि केवलम् एतावदेव, राजविषये नृपविषयेपि
अस्माकं शास्त्रे पूर्वतः एव उद्घोषितं वर्तते दुष्टस्य दण्डः सुजनस्य पूजा न्यायेन च कोशस्य संप्रवृद्धिः अपक्षपातोऽर्थिशूरास्त्ररक्षा पंचैव यज्ञाः कथिताः नृपाणां पश्यन्तु अस्माकं देशे एव नहीं समग्रेपि विश्वे अधुना ये सन्ति राज्यारूढ़ाः जनप्रतिनिधयः राष्ट्रपतयो वा ते स्वकीयं कर्म निर्वहन्ति जानन्ति स्वकर्तव्यं तत्र अस्मदीयं शास्त्रम् उपदिशति तस्य अवश्यं ते पालनं कुर्वन्ति एतच्च पालनं सर्वदा भवेत् तदर्थमपि संस्कृतशास्त्राणाम् अध्ययनम् अध्यापनं निरन्तरम् आवश्यकं वर्तते इति सान्दर्भिकता वर्तते एव। अयि भोः पश्यामो वयम् अस्मत्पूर्वजैः अस्मान् उपकर्तुं संस्कृतं नाम दैवी भागरूपम् अमूल्यं कुलधनं दत्तम् अस्मभ्यं यत्समं ततोऽभ्यधिकं वा न प्राप्यते महीतले नास्ति कोऽपि विषयः यश्चानया संस्कृतवाण्या न विवृतः श्रुति स्मृति पुराणेतिहासादिभिः अनेकधा प्रवृत्ति निवृत्ति चानयैव उपदिष्टे एतादृश विशिष्ट ज्ञान विज्ञान प्रतिपादकानां शास्त्राणां संरक्षण भारः अस्माकं स्कन्धोपरि वर्तते भारतीय यूनां स्कन्धोपरि वर्तते भारतीय नागरिकाणां च स्कन्धोपरि वर्तते एतस्यैव रक्षणेन भारतीय संस्कृतेः रक्षा संस्कृति रक्षण माध्यमेन च राष्ट्रस्य रक्षा दृग्गोचरी भूता दृश्यते चापि अतएव सहस्राधिक वर्षाणां पारतन्त्र्येणापि भारतं राष्ट्रम् अक्षुण्णं तिष्ठति इति विश्वमनीषा मनुते तथापि संस्कृत वाङ्मयस्य कृते कठिनोऽयं कालः। अयि भोः अस्माकं संस्कृत धर्मिणः विश्वस्य अशेष भाषाणां मूलं भारतीय भाषाणां च जननीयं संस्कृत भाषा तस्यां वर्णितं च ज्ञान विज्ञानादिकम् अधुना उपेक्ष्यते सार्ध शताधिक वर्षेभ्यः प्रचलन्ती पाश्चात्य शिक्षा प्रणाली अधुना बहुद्रव्य साध्या चापि बहूनां भारतीयानां मनांसि पाश्चात्य संस्कृत्यां रञ्जयन्ति सदाचार शून्या प्रतीयते अत्रार्थ कामयोः पूर्तेः प्राधान्यम् अनया क्रमशः संस्कृतं प्रति आदरः दूरीकृतः अतएव प्ररूढस्य विद्वेषः सर्वत्र दृश्यते केचन कालेस्मिन् संस्कृत विद्यायाः अनुपयोगितां वदन्तोपि भ्रान्तमतयः दृश्यन्ते अन्यान् अपि भ्रामयन्ति इति किन्तु भवन्तः जानन्तु अस्माकम् आचार्यः दण्डी उक्तवान् संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः किं देवस्य इयं भाषा देवादागता वा अतः दैवीवागस्ति नहीं स्ववैशिष्ट्य कारणादियं दैवीवाग् अन्वर्थिका वर्तते भवन्तः पाणिनेः दिबु क्रीडा विजिगीषा द्युति मद स्तुति मद मोद स्वप्न कांति गतिषु इति धातुं पठन्ति देवनं देवः घञ प्रत्ययान्तः यस्यार्थो भवति क्रीडनं जेतुम् इच्छा व्यवहारः द्युतिः प्रकाशः स्तुतिः मोदः आनन्दः मदः गर्वः स्वप्नः कान्तिः इच्छा गतिश्च अतः क्रीडायाः व्यवहारस्य
द्युतेः स्तुतेः मोदस्य गर्भस्य स्वप्नस्य इच्छायाः गतेश्च पूरिकात्वेन इयं देवी वाग् अस्ति इति जानन्तु अस्माकं शास्त्राणां सान्दर्भिकता अस्मिन्नेव वर्णने निहिता वर्तते। भवन्तो जानन्ति यत् भारतस्य उन्नत्यै विघ्नरूपाः भोगमूलकाः सप्तदोषाः महात्मना गांधी महोदयेन प्रतिपादिताः आसन्। ते च तत्त्वरहिता राजनीतिः, बिना परिश्रमं संप्राप्ता संपत्तिः, अंतः साक्ष्यानवरुद्धो भोगः, शीलच्युता विद्या, नीतिशून्यं वाणिज्यं, त्यागहीना अर्चना, मानवीयतारहितं विज्ञान। एतेषाम् अंतरायाणाम् अपाकरणाय संस्कृत विद्यैव समर्था। स्वामी विवेकानन्दः वदति अवोचच्च सैव विद्या सम्पादनीया यया शीलं वृत्तम् अन्तस्तत्त्वञ्च प्रवर्धेरन् बुद्धिश्च असंकुचिता भवेत् आत्मतत्त्वञ्च अप्रतिहतं भवेत्। एतादृशी विद्या एव भर्तृहरिमते एव मुक्ता। विद्या नाम नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनम्। विद्या भोगकरी यशः सुखकरी विद्या गुरूणां गुरुः। विद्या बंधुजनो विदेश गमने विद्या परम दैवतम। विद्या राजसु पूज्यते नहि धनम विद्या विहीनः पशु। संस्कृत वाङ्मये राष्ट्रं समाजः विश्वं च कीदृशं भवेत् इति भृशं वर्णितं वर्तते। संस्कृतज्ञाः राष्ट्राय समाजाय विश्वजनाय च किं किं योगदानं कर्तुम् अर्हन्ति इति किञ्चित् वक्तुम् इष्यते। राष्ट्रैक्याय योगदानम् अस्माकं राष्ट्रगाने जनगणमन इत्यत्र पञ्जाबतः कन्याकुमारीं यावत् भारतस्य एकतायाः प्रतिपादनं दृश्यते। किन्तु इयम् अवधारणा कुतः आगता? भवन्तः जानन्ति इयम् अवधारणा आदिकवेः वाल्मीकेः प्रेरणयैव लब्धा वर्तते। पश्यन्तु, आदिकविः वाल्मीकिः वदति रामायणे द्राविडाः सिन्धुसौवीराः सौराष्ट्रा दक्षिणापथाः बंगांग मगधा मत्स्याः समृद्धाः काशीकोशलाः। अस्माकं राष्ट्रगाने विंध्य हिमाचल यमुना गंगा इति एकत्रैव पर्वतस्यापि चर्चा वर्तते। गंगा यमुनयोः द्वयोरेव नद्योः चर्चा वर्तते। किन्तु भारतस्य अखंड भौगोलिकी एकता प्रतिपादिताया अस्माकं वाल्मीकि रामायणे तत्र देशवर्णनेन साकं पर्वतस्य पृथक् वर्णनं कृतं वर्तते। महेन्द्रो मलयः सह्यः शुक्तिमान् दक्षपर्वतः विन्ध्यश्च पारियात्रश्च सप्तैते कुलपर्वताः। वस्तुतः एतत् सर्वं राष्ट्रैक्याय योगदानं यच्छति। किञ्च यदा भारतीयः स्नाति प्रतिदिनं तदा तासां पवित्र नदीनां या च पवित्रा नदी भारतस्य विभिन्नेषु प्रान्तेषु प्रवहति
तस्य उच्चारणं कुर्वन्ति गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु। पश्यन्तु केवलं धर्माय एतत् सर्वं कल्पितं वा? नहीं नहीं, एतत् सर्वम् अस्माकं शास्त्रेषु राष्ट्रस्य ऐक्याय कल्पितमासीत्। अधुनापि अतएव संस्कृतशास्त्राणां सान्दर्भिकता वर्तते एव। किंच वाल्मीकि रामायणस्य एतादृशं वर्णनम् अधिकम् उदात्तं दृश्यते। किंच नगरीणां पृथक् चर्चा केवलं धर्माय नास्ति। अयोध्या मथुरा माया नगरीणां किंच अहल्यादि पंच कन्यानां च वर्णनपर्णकं संस्कृत साहित्यं किं द्योतयति? वस्तुतः अहल्यादि पंच कन्यानां वर्णनं नारी सम्मानस्य वर्णनं वर्तते। वस्तुतः अयोध्यादि नगरीणां वर्णनं समग्रेपि राष्ट्रे याः नगर्यः महत्वपूर्णाः सन्ति अस्माकं देशम् ऐक्यसूत्रे बध्नन्ति तासां ख्यापकम् अर्थात् संस्कृत साहित्यं भारतीय संस्कृति सभ्यता ख्यापकं बहुभाषा भाषिणं भारतं प्राचीन कालादेव ऐक्यसूत्रे बध्नाति। केचन वदन्ति राष्ट्रस्य राज्यस्य अन्ताराष्ट्रस्य चावधारणा संस्कृतवाङ्मये नास्ति इति। भोः ते प्रायः न जानन्ति। तत्र अस्माभिः वक्तव्यं भद्रमिच्छन्तः ऋषयः स्वर्विदस्तपोदीक्षाम् उपनिषेदुरग्रे ततो राष्ट्रं बलम् ओजश्च जातं तस्मै देवाः सम्मनन्तु। अथर्ववैदिकः अयं मन्त्रः राष्ट्राणि वै विशः श्रीर्वै राष्ट्रं ऋतं सत्यं तपो राष्ट्रं श्रमो धर्मश्च कर्म च भूतं भविष्यदुच्छिष्टे वीर्यं लक्ष्मीर्बलं बले। वयं राष्ट्रे जागृयाम पुरोहिताः यजुर्वेद वचनम् इति भवन्तः स्मरन्तु, जनान् स्मारयन्तु यत् राष्ट्रीय अवधारणा कीदृशी वर्तते। भूमि सूक्ते अन्ताराष्ट्रीय भावना स्पष्टं दृग्गोचरी भवति। यथा माता भूमिः पुत्रोऽहं पृथिव्याः किंच माता पृथिवी मह्यं ऋग्वेदे पृथ्वी धारकंच तत्त्वं सत्यं बृहदुग्रं दीक्षा तपो ब्रह्म यज्ञः पृथ्वीं धारयन्ति अथर्ववेदे। पुनः सर्वे जानन्ति अधुना वसुधैव कुटुम्बकम् इति। किंच यत्र विश्वं भवत्येकनीडम् इत्यादि वचनानि अन्ताराष्ट्रीय भावनां प्रसारयन्ति दृश्यन्ते अधुनापि। समाजाय संस्कृत वाङ्मयम् उदात्ततां सामाजिक समरसतां जाति वर्ण भेद रहित मानव मात्र कल्याणम् इत्यादि विषयं वर्णयन्ति। यथा यथेमां वाचं कल्याणी मावदानि जनेभ्यः ब्रह्म राजन्याभ्यां शूद्राय चार्याय स्वाय चारणाय च। शुक्ल यजुर्वेदस्य अयं मंत्रः। मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे। भोजन विषय पश्यन्तु। केवलाधो भवति केवलादि। अद्य सर्वेषां कृते भोजन व्यवस्था आवश्यकी वर्तते। न केनापि स्वयमेव भोजनेन तृप्तेन भाव्यम् अपितु अन्येषामपि उपकारः करणीयः इति वचनम् अधुना अस्मान् बोधयति। पुनः मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे तैः साकं
पीड़ितैः साकं मित्रवत् व्यवहारः अस्माभिः करणीयः। किंच मित्रदृष्ट्यैव ते द्रष्टव्याः। मनः कीदृशं भवतु समानमस्तु वो मनो यथा वः सुसहासति। वयं कीदृशं वचनं श्रोष्यामः तद्विषये भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यत्राः। एतद् वचनं किं ज्ञापयति? वस्तुतः कल्याणकारिणी एव वाक् सर्वत्र व्यवहर्तव्या, न च जनाः तर्जनीयाः। भद्रमेव द्रष्टव्यं भद्रमेव दर्शनीयं। किंच धन विषये किं कथयति अस्माकं शास्त्रम्? ईशावास्यमिदं सर्वं यत्किंच जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः मा गृहः कस्यचित् धनम्। वस्तुतः आवश्यकता अधुना अस्य वचनस्य पालनस्य अधिका दृश्यते। अधुना यस्तु सर्वाणि भूतानि आत्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते इत्यादि वचनानि संस्कृत साहित्य वर्णित सामाजिक समरसतादिकं स्पष्टं निदर्शयन्ति। परिवार सौमनस्य विषये अथर्ववेदे उच्यते तन्मया पूर्वम् उक्तं यत् राजा कीदृशः भवेदिति। दुष्टस्य दण्डः सुजनस्य पूजा भवेत् न्यायेन कोशस्य वृद्धिर्भवेत् अर्थेषु पक्षपातो न भवेत् राष्ट्ररक्षा भवेत्। एतत् सर्वं किं द्योतयति? किं द्योतयति? अस्माकं शास्त्रेषु वर्णिताम् उदात्त भावनां द्योतयति। किंच एतत् सर्वं संस्कृत शास्त्राणां सान्दर्भिकतामेव द्योतयति। एतदपि वक्तुं शक्यते अस्माकं वैदिकः ऋषिः समग्रेऽपि विश्वे पर्यावरण संबंधिनः ये दोषाः अधुना उत्पन्नाः दृश्यन्ते तद्विषये पूर्वतः एव सन्नद्धाः। वस्तुतः ते ज्ञातपूर्वाः आसन् यत् पर्यावरण संबंधिन्यः समस्याः आगमिष्यन्ति। अतः वैदिक मंत्रे पूर्वमेव ते एवं अकल्पयन्। मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। अहमपि अद्य शास्त्राणां प्रासंगिकता वर्णन प्रसंगे उपदेष्टुम् इच्छामि। किंच कामनां करोमि यत् भवतां जीवनं मधुमयं भवेत्। कामये च समस्त जीवानां जीवनं मधुमयं भवेत्। ब्रह्मांड नियामकस्य भगवतः कृपया इति अत्रैव अहं स्वकीय वाचः विरमामि। जयतु संस्कृतं जयतु भारतम्।